संस्कृत भाषा चिरकालादेव भारतस्य विशिष्टाभिज्ञान रूपिणी वर्तते अनेनैव कारणेन यूनेस्को संस्थया संस्कृत संबंधी कृतत्वानि मानवतायाः अमूर्त सांस्कृतिक रिक्त सूच्याम् अस्ति परिचिन्नितानि। संस्कृत संबद्धं विश्वस्य प्राचीनतमं नाट्यमञ्चनं केरले कुडियट्टम् इति नाम्ना अभिज्ञायते। Government of India is doing wonderful job to preserve this the legacy of Sanskrit, and that is all the more reason that it is important that this Kutiyattam is surviving and then developing, I mean this sustained, because it encapsulates rich Sanskrit languages 2000 year old, but not just a scientific language, but it's a rich art language. कुडियट्टम नृत्य नाट्ये पात्रैः प्रस्तुत भाव भंगिमाभिः नाट्यशास्त्रे वर्णिताः सर्वे रसाः सुतराम आश्रवन्ति प्रकटी भवन्ति च। मुख्य रूपेण नयनैः प्रदर्श्यमानः नयनाभिरामोऽभिनयः सर्वेषां चेतांसि हरति निगूढ भावांच प्रकटयति। If you want to become a Kutiyattam artist, you have to master the Sanskrit language, and the aesthetics of Kutiyattam is being built by the interpretation of the Sanskrit language, like Anvaya, Anvaya Artha. दिल्ल्यां सद्य एव महाकवि भास विरचिते अभिषेक नाटके अंतर्भूतस्य बालीवधम् इति प्रसंगस्य मंचनम् अनुष्ठितम्। इदं मनोमोहकं मंचनं त्रिषु अंकेषु विभक्तम् आसीत्। तत्र च श्रीराम लक्ष्मणौ हनुमान सुग्रीवः बाली ताराचेति पात्राणां प्रस्तुतीकरणे तत्तत् पात्रैः देवभाषया संस्कृतेन एव संवादाः साध्यन्ते स्म। इट इज फ्रॉम भाषा अभिषेक नाटकम्। सो अबाउट द प्रैक्टिस, यू नो, फॉर लर्निंग कुडियट्टम इट इज अ वेरी टायरिंग एंड हार्ड प्रोसेस। सो इट इंक्लूड्स making your vocabulary as well as your speech control, breath control, everything perfect while you perform on stage. So it has that kind of practices included in it. So that's how we are able to perform in the stage for after the practice of this much years. About the Kutiyattam, it's as you told, it's such a tiring process. Like it takes about 14 to 15 years for an actor to become just an average one. That is just to perform like an average actor. It takes that's a minimum 15 years is a minimum one, and after that, after 15 years, each year we performing and when we practice, it becomes more and more, it's more and more like comfortable, and it will become more attractive, it will become more impressive in the stage. संपूर्ण मिदम नाट्याभिमंचनम किष्किंधारण्य के घटते यस्मिन् प्रथमे अंके सुग्रीवः स्वीयं भ्रातरं बालिनं युद्धाय समाह्वयति। द्वितीये अंके तारा बालिनं युद्धात् वारयति, परंतु बाली सुग्रीवं निजरिपुं मत्वा समराय समुद्यतो भवति। तृतीये अंके बाली श्रीरामस्य शरैः निहन्यते। बाली स्वकीयानि असत्कर्माणि परिज्ञाय तदर्थं श्रीरामाय क्षमायै प्रार्थयति, सुग्रीवं च निजसुरम्य राज्यस्याधिकारी घोषयति।
विगत द्विसहस्र वर्षेभ्यः केरल प्रदेशस्य मन्दिरेषु प्रस्तूयमानायाः कुडियट्टम् इत्याख्य संस्कृत नाट्यविधायाः सम्प्रति वैश्विकी मान्यता सञ्जायते येन नाट्यविधेयम् उद्यानेषु अपि रात्रौ अभिमञ्चते छायांकनकारेण सुमित नौटियालेन सह अहम् सुनील जोशी डीडी न्यूज नवदिल्ली